श्रीगुरुभ्यो नमः। वागीशाद्या सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। प्रथमाध्यायस्य चतुर्थे पादे षष्ठम् अधिकरणं वाजपेयाधिकरणम्। द्वितीयाधिकरणम् आरभ्य पंचमाधिकरण पर्यन्तं चत्वारि निमित्तानि प्रदर्शितानि। नामधेये चत्वारि निमित्तानि प्रदर्शितानि। वाक्य किं मत्वर्थलक्षण भयात् कर्मनामधेयत्वम् एवं वाक्यभेद भयात् तदनन्तरं तत्प्रख्यशास्त्रात् तदनन्तरं तद्व्यपदेशात् इति क्रमेण चत्वारि निमित्तानि तत्र प्रदर्शितानि। वाक्यभेदः अनन्तरं प्रथमं तु मत्वर्थलक्षण अनन्तरं वाक्यभेदः अनन्तरं तत्प्रख्यशास्त्रम् अनन्तरं तद्व्यपदेशः इति चत्वारि निमित्तानि। अत्र यानि निमित्तानि प्रदर्शितानि तत्सर्वम् आक्षिप्य अत्र समाधानं दीयते। अर्थात् प्रकृतस्थले वाजपेय इत्यत्र वाजपेय शब्देन गुणः विधीयते वा कर्म नाम वा इति विचारः, स एव विचारः। परन्तु पूर्वोक्तं सर्वम् आक्षिप्य समाधीयते। तत् कथम् इति अग्रे पश्यामः। इदं सर्वं किमर्थम् उक्तम्? अत्र आक्षेपिकी संगतिः अस्ति इति प्रदर्शनार्थम्। आक्षेपः इत्युक्ते कस्य आक्षेपः? न केवलं पूर्वोक्तनिमित्तस्य आक्षेपः किन्तु सर्वस्यापि इति प्रदर्शनार्थम् एवं निरूपणं कृतम्। षष्ठाधिकरणम् आरचयति। यजेत वाजपेयेन स्वाराज्यार्थीत्यसौ गुणः नाम वा गुणता तन्त्रयोगात् गुणफलद्वये साधारण यजेः कर्मकरणत्वेन तन्त्रता त्रिकद्वयं विरुद्धं स्यात् तन्त्रतायां फलं प्रति उपादेय विधेयत्व गुणत्वाख्यं त्रिकं यजेः उद्देश्यानुक्ति मुख्यत्व त्रिकं तस्य गुणं प्रति। इतोपि एकः श्लोकः। त्यक्त्वा तन्त्रं तदावृत्तौ वाक्यं भिद्येत तेन सह वाजपेयेति शब्दोऽपि कर्मणामाग्निहोत्रवत्। वाजपेयेन स्वाराज्यकामो यजेत इत्यत्र वाजपेय शब्देन गुणः विधीयते। वाजपेयाख्येन सोमयागेन स्वाराज्यं भावयेत् इति वाक्यार्थः सिद्धान्ते भविष्यति। वाजपेय शब्दः सोमयागस्यैव अपरं नाम वर्तते, अथवा तत्र अवान्तरकर्मभेदः वर्तते। अर्थात् सोमयागे अयं कश्चन प्रकारः। वाजपेयेन स्वाराज्यकामो यजेत इत्यत्र वाजपेय शब्देन गुणः विधीयते इति कः वदति? पूर्वपक्षी एवं कथयति। गुणः विधीयते इत्युक्ते कः गुणः विधीयते इति चेदुच्यते वाजशब्दः अन्नवाची। अन्नवाची भवति वाजशब्दः। वाजः इति शब्दस्य अन्नम् इत्यर्थः। वेदे बहुत्र एवं दृश्यते। वाजशब्दस्य अन्नम् अर्थः इति तु बहुत्र दृश्यते। तदादाय पूर्वपक्षी कथयति तत्र समग्रं नामधेयं किम् अस्ति? वाजपेयम् इति वर्तते। केवलं वाजम् इति नास्ति। अतः तत्र पेय शब्दस्य अर्थं वदति तच्च अन्नं पेयं पातुं योग्यं किं भवति? सुराद्रव्यं। तर्हि अत्र अन्नं सुराद्रव्यं विधीयते इत्यर्थः। द्रव्यद्वयम् इति नास्ति।
तद् अन्नं किं द्रव्यं किं रूपम् इति चेत् सुराद्रव्यम् इत्यर्थः। तच्च अत्र गुणः सुराग्रहाणाम् अनुष्ठेयत्वात्। तच्च अत्र तच्च इत्युक्ते सुराद्रव्यम् इत्युक्तम् अन्नं, स एव अत्र गुणः। कुतः? सुराग्रहाणाम् अनुष्ठेयत्वात्, प्रकृते तेषामेव अनुष्ठानं वर्तते इति कृत्वा। एतावता पूर्वपक्षी स्वकीयां स्थितिं पक्षं वदति अवदत्। इतः परं तत्र विचारः। ननु गुणत्वे वाजपेय गुणवता यागेन स्वाराज्यं भावयेत् इति मत्वर्थलक्षणा प्रसज्येत। पश्यन्तु, अत्र पूर्वोक्त निमित्तं सर्वम् अनुद्य तदत्र न भवति इति पूर्वपक्षिणा निरूप्यते। अत एव सर्वमपि आक्षिप्यते इति आदौ एव उक्तम्। अधुना सः मत्वर्थलक्षणां सिद्धान्तिना आपादितां निवारयति। कथमिति पश्यन्तु। कदाचित् सिद्धान्ती एवं पृच्छेत, किमिति? वाजपेयी अत्र गुणः अपि विधीयते, कर्म अपि विधीयते चेत् तत्र सामानाधिकरण्य संपादनार्थं वाजपेय पदे वाजपेयवान् अर्थात सोमवता इतिवत् वाजपेय शब्दः गुणवाची, तद्वान् यागः वक्तव्यः। तदर्थं मत्वर्थलक्षणा अपेक्षिता भवति। तथा च वाजपेय गुणवता यागेन स्वाराज्यं भावयेत् इति किल अर्थः वक्तव्यः। तदानीं कः दोषः भवति? मत्वर्थलक्षणा प्रसज्येत। अर्थः गृहीतः वा? गृहीतः इति चेत् पर्यं प्रश्न तावत्पर्यन्तं प्रश्नः। मयिवं तथा नास्ति। कुतः नास्ति? सकृदुच्चरितस्य शब्दस्य यजेता इति आख्यातस्य वाजपेय गुणे स्वाराज्य फले च तंत्रेण संबंध अंगीकारात्। तंत्र संबंधः इत्युक्ते उभय संबंधः। उभय संबंधः इत्युक्ते तत्र पदार्थद्वयं किम् इत्युक्ते पश्यन्तु। वाजपेय शब्देन द्रव्यमुच्यते पूर्वपक्षे। सः एकः पदार्थः, एकः संबंधी। एवमेव फलं स्वाराज्य संबंधः, फल संबंधः वा इति। सः अपरः पदार्थः, अपरः संबंधी। तयोः संबंधिनोः वाजपेयस्य संबंधः, उभाभ्यां वाजपेयस्य संबंधः भवति इति उच्यते। स एव तंत्र संबंधः इति उच्यते। पश्यन्तु, सकृदुच्चरितस्य यजेत इत्याख्यातस्य वाजपेय गुणे स्वाराज्य फले च तंत्रेण संबंध अंगीकारात्। वाजपेयेन द्रव्येण स्वाराज्याय यजेत इत्येवम् उभय संबंधः। एवं उभय तंत्र संबंध अंगीकारे वाक्यार्थः कीदृशः निष्पन्नः भवति इति चेत् वदति वाजपेयेन द्रव्येण स्वाराज्याय यजेत इत्युभय संबंधः भवति। अयमेव तंत्र संबंधः न्यायप्रकाशेऽपि उक्तः। स्मर्यते वा? तंत्र संबंधः इति संबंध सामान्येन अन्वयः धात्वर्थस्य इति कश्चन पक्षः उक्तः। स एव तंत्र संबंधः इति उच्यते। पश्यन्तु, एतावता किम् उक्तम्? उभय संबंधः भवति इत्युक्तम्। तदानीं कश्चन प्रश्नः भवेत्। कः प्रश्नः? उभय संबंधे उक्ते निरूपिते कः दोषः प्रसज्येत? वाक्यभेद दोषः प्रसज्येत इति सिद्धान्तिना उच्यते। तस्य उत्तरं। प्रश्नः अवगतः वा? अवगतः। अवगतम्। ननु गुणसंबंधे सति वाजपेय गुणेन यागं कुर्यात् इति यजेः कर्मकारकत्वं भवति।
फलसम्बन्धे तु यागेन स्वाराज्यं सम्पादयेत् इति करणकारकत्वं भवति। पश्यन्तु, एकस्यैव यागस्य उभयत्र सम्बन्धः चेत् समानप्रकारेण भवितुं नार्हति। एकत्र करणत्वेन अन्वयः, एकत्र साध्यत्वेन अन्वयः। तद्वदति ननु इत्यारभ्य प्रश्नपृच्छकः यः अस्ति सः एवं वदति। एकस्यैव यागस्य उभयत्र सम्बन्धः यदा उच्यते तदा उभयत्र समानप्रकारेण अन्वयः नास्ति। यागस्य एकत्र गुणत्वेन एकत्र साध्यत्वेन इति निरूपयति। सकृदुच्चरितस् किं ननु गुणसम्बन्धे सति वाजपेयगुणेन यागं कुर्यात् इति यजेः कर्मकारकत्वं भवति इति एकः सम्बन्धः निरूपितः। फलसम्बन्धे तु यागेन स्वाराज्यं सम्पादयेत् इति करणकारकत्वं। ततः कथं तदुभयसम्बन्धः इति चेत् एतावत्पर्यन्तं सिद्धान्तिपक्षतः प्रश्नः पृष्टः। नायं दोषः इत्यारभ्य पूर्वपक्षिणा उत्तरमुच्यते। नायं दोषः, कुतः दोषो नास्ति? मया यागस्य करणत्वेन अन्वयः एकत्र, तस्यैव यागस्य साध्यत्वेन अन्वयः इति नोच्यते। सम्बन्धविशेषः न निर्दिश्यते, किन्तु सम्बन्धसामान्येन अन्वयः, अर्थात् यागस्य फलेपि अन्वयः द्रव्येपि अन्वयः इत्येवम् उच्यते। सः सम्बन्धविशेषः कः इति नोच्यते। सम्बन्धसामान्येन आदौ अन्वयः, तदनन्तरं सम्बन्धविशेषः कः इति ज्ञायते। तथा अस्तु, क्लेशो नास्ति इति वदति। नायं दोषः यजेः साधारणत्वेन द्विरूपत्व संभवात्, अर्थात् करणत्वेन साध्यत्वेन इति संबंध विशेष निर्देशो नास्ति, सामान्येन अन्वयः। तदानीं तु उभयत्रापि संबन्धः सिद्ध्यति। यजेः साधारणत्वेन द्विरूपत्व संभवात्। यजेत इत्यत्र प्रकृत्या यागः उक्तः, प्रत्ययेन भावना उक्ता, तयोस्तु समभिव्याहारात् सम्बन्धमात्रं गम्यते। सिद्धान्तिनं दृष्ट्वा पृच्छति, यजेत इत्यत्र प्रकृत्या यागः उच्यते, प्रत्ययेन विधिः, तत्र अन्वयः वक्तव्यः। विधिर्वा भावना इति अस्तु, नवीनमतानुसारेण आर्थी भावना, तत्र अन्वयः वक्तव्यः धात्वर्थस्य। तत्र करणत्वेन अन्वयः इति भवता सिद्धान्तिना अङ्गीक्रियते। तत्र करणत्वबोधकं पदं किमपि अस्ति वा इति पृच्छति पूर्वपक्षी। तत्र किमपि पदमस्ति वा? यजेत इत्यत्र यागस्य करणत्वेन सम्बन्धं बोधयितुं कोऽपि शब्दः अस्ति वा? पश्यन्तु, दध्ना जुहोति इति वाक्यम् अस्माभिः दृष्टं। तत्र दध्नः करणत्वेन अन्वयः इति अस्माभिः अङ्गीक्रियते। तत्र करणत्वं बोधयितुं शब्दः अस्ति न वा? तृतीया विभक्ति प्रत्यय, तृतीया विभक्तिः अस्ति। सः विभक्तिप्रत्ययः करणत्वं बोधयति। तद्वत् यागस्य भावनायाम् अन्वये वक्तव्ये, तत्रापि विशिष्य करणत्वेन अन्वये वक्तव्ये कोऽपि शब्दः अस्ति वा इति पृच्छति। किं शब्दः अस्ति वा? वाजपेयेन इत्यत्र तृतीया। तत्र अस्तु, तत्र तु तत्पदम् अधुना सन्दिग्धं, तदादाय विचारः न क्रियते। आदौ धात्वर्थस्य करणत्वम् इति निरूपणीयं, तदनन्तरं तस्यैव संज्ञा वर्तते वाजपेय इति संज्ञा वर्तते इति निरूपणीयं। ततः वाजपेयेन इत्यत्र विद्यमाना तृतीया धात्वर्थमेव धात्वर्थनिष्ठं करणत्वमेव बोधयति इति सर्वम् अन्ते वक्तव्यम्। अधुना यजेत इत्यत्र यागस्य भावनायाम् अन्वयबोधनार्थं तत्र किञ्चित् कारणं वर्तते, गमकं वर्तते, समभिव्याहारः वर्तते, समान अभिधान समान पदश्रुतिः वर्तते। धात्वर्थस्य भावनायाम् अन्वयः कथम् अस्माभिः अङ्गीक्रियते? समान पदश्रुत्या।
तर्हि सम्बन्धं बोधयितुम् अन्वयं बोधयितुं तत्र किञ्चित् अस्ति, परन्तु यागस्य करणत्वेन अन्वयं बोधयितुं कश्चन शब्दः वर्तते वा इति प्रश्नः। किम् उत्तरं? नास्ति इत्येव उत्तरं। नास्ति इति वदति। तदेव। अतः सम्बन्ध सामान्यमेव तत्र अवगम्यते, तदपि कथं समानपदश्रुत्या अवगम्यते। पश्यन्तु, यजेत इत्यत्र प्रकृत्या यागः उक्तः, प्रत्ययेन भावना उक्ता, तयोस्तु अर्थात् धात्वर्थ भावनयोः समभिव्याहारात् अर्थात् पदश्रुत्या सम्बन्धमात्रम् अवगम्यते, न तु करणत्वेन वा कर्मत्वेन वा तथा। तच्च कर्मत्व करणत्वयोः साधारणम् अन्वयः यः लब्धः समानपदश्रुत्या सः सम्बन्ध सामान्यं लब्धः इति लब्धमिति कृत्वा साधारण उभय साधारणम् इति। तच्च कर्मत्व करणत्वयोः यः तच्च इत्युक्ते यः सम्बन्धः लब्धः सः कर्मत्व करणत्वयोः साधारणम्। न खलु तत्र कर्मत्वस्य करणत्वस्य वा साक्षात् अभिधायिका काचित् असाधारणी विभक्तिः श्रूयते। असाधारण विभक्ति इत्यस्य अयम् अभिप्रायः। कर्मत्वं कया विभक्त्या उच्यते? कर्मत्वं द्वितीयया विभक्त्या, एवं करणत्वं तृतीयया विभक्त्या उच्यते। तर्हि तत्र असाधारणी विभक्तिः वर्तते द्वितीया तृतीया इति, कर्णत्व कर्मत्वादि बोधिका। तद्वत् कापि विभक्तिर्नास्ति। न खलु तत्र कर्मत्वस्य करणत्वस्य वा साक्षात् अभिधायिका काचित् असाधारणी विभक्तिः श्रूयते। अतः साधारणस्य यजेः उभाभ्यां युगपत् सम्बन्धे सति यथोचित सम्बन्ध विशेषः पर्यवस्यति। अन्ते आदौ यागस्य उभयत्र सम्बन्ध सामान्येन अन्वयः, अनन्तरं सम्बन्ध विशेषे सः सामान्यः पर्यवस्यति। एवं तन्त्रेण सम्बन्ध अंगीकारेण वाजपेय द्रव्येण यागं कुर्यात् इत्यर्थस्य लभ्यमानत्वात् गुणविधित्वे अपि नास्ति मत्वर्थलक्षण। यदा अस्माभिः गुणविशिष्टधात्वर्थः विधीयते इति अर्थः वर्णनीयः स्यात् तदानीं मत्वर्थलक्षणायाः अपेक्षा भवेत्। अत्र तु तथा नास्ति, एकस्यैव उभयत्र अन्वयः उक्तः, तस्मात् अत्र मत्वर्थलक्षणा नास्ति। एवमेव अस्माभिः उद्भिदादि स्थलेपि वक्तुं शक्यते। उद्भिदा यजेत इत्यत्र आदिषु अपि एवमेव वक्तुं शक्यते, क्लेशो नास्ति। अधुना यः प्रकारः पूर्वपक्षिणा प्रदर्शितः स एव प्रकारः तत्र आश्रयितुं शक्यः एव। अर्थः पङ्क्त्यर्थः गृहीतः वा? एवं तन्त्रेण इति या पङ्क्तिः उक्ता तस्याः अर्थः अवगतः। यदि उद्भिदादिष्वपि एवं गुणविधिः स्यात्, एवं अधुनैव अस्माभिः चिन्तितम्, उद्भिदादिष्वपि एवं रूपेण अर्थात् तन्तसम्बन्धम् आदाय अर्थवर्णनं क्रियते चेत् तर्हि तान्यपि वाक्यानि अत्र उदाहृत्य तदीय सिद्धान्तः पुनः आक्षिप्यताम्। तर्हि तत्सर्वमपि अत्र अनुद्य तत्रापि आक्षेपः क्रियते। अर्थात् वाक्यभेदो नास्ति, मत्वर्थलक्षणादिकं नास्ति इति आक्षेप्तुं शक्यते एव इति एतावता पूर्वपक्षः उक्तः। एवं प्राप्ते ब्रूमः यजेः तन्त्रेण उभय संबंधे सति विरुद्ध त्रिकद्वय आपत्तिः स्यात्। अस्माभिः विरुद्ध त्रिकद्वयं पठितं किल न्यायप्रकाशे आरम्भे, तत्सर्वम् अस्मिन् अधिकरणे निरूपितमेव। पश्यन्तु, विरुद्ध त्रिकद्वयं किं? तत्र प्रथमम् एकत्रिकम् उच्यते। उपादेयत्वं विधेयत्वं गुणत्वं च इत्येकं त्रिकम्, उद्देश्यत्वम् अनुवाद्यत्वं मुख्यत्वं च इति अपरं त्रिकम्। तत्र उद्देश्यत्वादयः त्रयः
प्रकृतस्थले स्वाराज्य फलनिष्ठाः धर्माः। फले अधुना उद्देश्यत्वं वर्तते एवं अनुवाद्यत्वम्, उद्देश्यं तदेव भवति इति कृत्वा उद्देश्यत्वं तत्र वर्तते। अनुवाद्यत्वम् इत्युक्ते प्राप्तम्, अन्येन प्रमाणेन प्राप्तं। स्वर्गः कः इति अत्र नूतनतया नोच्यते। वेदे वा पुराणे वा प्रसिद्धः एव स्वर्गः अत्र गृह्यते इति कृत्वा प्राप्तः एव भवति। अनन्तरं मुख्यत्वं च तत्र वर्तते। तदेव उक्तं, तत्र उद्देश्यत्वादयः त्रयः स्वाराज्यफलनिष्ठाः धर्माः, उपादेयत्वादयः त्रयः साधनभूतयजिनिष्ठाः धर्माः। अधुना यागः फलं प्रति करणम् इति स्वीकृत्य व्यवहारः क्रियते, निरूपणं क्रियते। तस्याम् अवस्थायाम् उद्देश्यत्वादित्रिकं स्वर्गे भवति, उपादेयत्वादित्रिकं तु यागे भवति। उपादेयत्वादयः त्रयः साधनभूतयजिनिष्ठाः धर्माः। फलम् उद्दिश्य यजिः उपादीयते, अनुष्ठीयते इत्यर्थः। फलम् अनूद्य यजिः विधीयते। इदं सर्वं किमर्थम् उच्यते? फलमुद्दिश्य यजिः उपादीयते इत्युक्ते अनुष्ठीयते इति कृत्वा तत्र उपादेयत्वं भवति। एवं विधीयते यागः, नूतनतया बोध्यते, अतः विधेयत्वं तस्मिन्नेव यागे भवति इत्यर्थः। फलम् अनूद्य यजिः विधीयते, फलं प्रधानं भवति, यजिः उपसर्जनम्, उपसर्जनं नाम गुणः इत्यर्थः। फलस्य उद्देश्यत्वं नाम मानस अपेक्षः विषयत्वाकारः। उद्देश्यत्वं नाम किम् इत्युक्ते पश्यन्तु, मम इदं भवतु इति इच्छा भवति किल, तादृश मानसिक इच्छायाः विषयः कः भवति? यः पदार्थः अपेक्षितः सः। स्वर्गः मम भवतु इति इच्छा इति चिन्तयतु, तर्हि इच्छा विषयः कः भवति? स्वर्गः भवति। तादृश विषयत्वमेव उद्देश्यत्वं। तत् कुत्र भवति? स्वर्गे भवति, प्रकृतस्थले। अर्थः गृहीतः वा? उद्देश्यत्वं नाम किमिति? एवम् अवश्यं। पशुः मम भवतु इति इच्छा भवति चिन्तयतु। उद्भिदा यजेत पशुकामः इत्यत्र काम्यकर्म एव क्रियते। तत्र पशुरूपफलं मम भवतु इति इच्छा आदौ भवति, अनन्तरमेव प्रवृत्तिः। वाक्यं दृष्ट्वा ज्ञायते, किं ज्ञायते? पशुरूपफलं प्रति उद्भिद्यागः साधनमिति ज्ञायते, आदौ जानाति। अनन्तरं तस्य इच्छा भवेत्, किमिति? पशुरूपं फलं मम भवतु इति भवति। एषा इच्छा। अस्याम् इच्छायां विषयः कः भवति? पशुः भवति। तर्हि पशुः इच्छा विषयः चेत् इच्छा विषयत्वं कुत्र भवति? पशौ भवति। तर्हि तदेव उद्देश्यत्वम् इति शब्देन उच्यते। तदेव इत्युक्ते पशुगत इच्छा विषयत्वम्। तर्हि पश्यन्तु, पशुगत इच्छा विषयत्वम् उद्देश्यत्वं चेत् तादृश इच्छा विषयः उद्देश्यं भवति। इदं तु अस्माभिः उद्भिदा यजेत पशुकामः इत्यत्र दृष्टं। प्रकृतस्थले पश्यन्तु, वाजपेयेन स्वाराज्यकामो यजेत इति वर्तते। तत्र स्वाराज्य कामना विषयः कः भवति? स्वाराज्यं भवति। तर्हि कामना विषयत्वं स्वाराज्ये भवति। तादृश कामना विषयत्वमेव उद्देश्यत्वम् इत्युच्यते। अधुना सम्यक् अवगमनं जातं किल? तदेव अत्र उक्तं। फलस्य उद्देश्यत्वं नाम मानस अपेक्षः।
विषयत्व आकारः यजेः उपादेयत्वम् अधुना किं निरूपितमस्ति इत्युक्ते उद्देश्यत्वं नाम किम् इति निरूपितम् अधुना अग्रे उपादेयत्वं नाम किम् इति निरूपयति यजेः उपादेयत्वं नाम अनुष्ठीयमानताकाराः अर्थात् अनुष्ठान विषयः इत्यर्थः अनुष्ठेयः अनुष्ठान विषयः इत्युक्ते अनुष्ठेयः पश्यन्तु दध्ना होमं करोति चेत् दधि अनुष्ठान विषयः भवति किल क्रिया विषयः भवति किल अनुष्ठानं नाम क्रिया तस्य विषयः तस्याः विषयः भवति इदम् अवगतं वा अवगतम् यथा कामना विषयः उद्देश्यम् इत्युच्यते तद्वत् अनुष्ठान विषयः चेत् सः उपादेयः भवति तद्गतम् अनुष्ठान विषयत्वम् उभयत्रापि विषयत्वं विषयत्वम् इत्येव उच्यते उभयत्रापि इत्युक्ते पश्यन्तु फले स्वर्गे इच्छा विषयत्वं वर्तते तत्रापि विषयत्वमेव उच्यते परन्तु इच्छा विषयत्वम् अस्ति चेत् तत् किं भवति उद्देश्यत्वं भवति वा उपादेयत्वं भवति वा उद्देश्यत्वम् अनुष्ठान विषयत्वं चेत् उपादेयत्वं भवति तदेव तावदेव यजेः स्वराज्य शब्दस्य स्वर्गम् इत्यर्थः नास्ति स्वराज्यम् इत्यस्य स्वकीयं राज्यं नष्टः भवति किल कदाचित् राजा स्वराज्यात् च्युतः भवति किल तेन इदं कर्म कर्तव्यं भवेत् कर्तव्यम् इत्युक्ते पुनः स्वकीयं राज्यम् इच्छति चेत् यथा अत्र अधुना 5 वर्षाणि यावत् राज्यं सम्यक् परिपाल्य सम्यक् नास्ति परिपाल्य सः पराजितः भवति पुनः अग्रे तस्य राज्यस्य सम्पादनार्थं किञ्चित् कश्चन इच्छति किल तेन इदं कर्म कर्तुं शक्यते इच्छा अस्ति चेत् तथा यजेः उपादेयत्वं नाम अनुष्ठीयमानताकारः तावुभौ मनः शरीर उपाधिकौ धर्मौ पश्यन्तु मनः शरीर उपाधिकौ धर्मौ इत्युक्ते कस्यचित् इच्छा भवति तस्मिन् कर्मणि कस्यचित् न भवति एवम् अनुष्ठाने प्रवृत्तस्यैव प्रवृत्ति विषयत्वं कुत्र भवति उपादेये गुणे सर्वथा भवति इति न यः अनुष्ठानं कर्तुम् इच्छति अनुष्ठाने प्रवर्तते तदीय अनुष्ठान विषयत्वं तत्र भवति गुणे अन्यथा न भवति नैव प्रवर्तते चेत् तत्र उपादेयत्वमपि न प्राप्नोति अनुष्ठान विषयत्वं कदा भवति अनुष्ठानं करोति चेदेव तत्र अयं विषयः अन्वितः चेदेव अग्निहोत्रमेव न करोति चेत् दध्नि तस्य पुरुषस्य गृहे यद् दधि अस्ति तस्मिन् दधनि अनुष्ठान विषयत्वं भवति वा सः अनुष्ठानमेव न करोति अग्निहोत्र अनुष्ठानं चेत् तत्र विद्यमान दध्नि कथं भवति नैव भवति इत्यर्थः अतः तावुभौ मनः शरीर उपाधिकौ धर्मौ अनुवाद्यत्व विधेयत्व धर्मौ तु शब्दोपाधिकौ पश्यन्तु इदं किमर्थम् उक्तम् उपादेयत्वं वा उद्देश्यत्वं वा किमादाय निरूपयितुं शक्यते इच्छामादाय अनुष्ठानमादाय इच्छा विषयत्वम् अस्ति चेदेव उद्देश्यत्वं सिद्ध्यति इच्छा विषयः नास्ति चेत् स्वर्गः कस्यचित् मम पशुः मास्तु इति चिन्तयति पशुविषयक इच्छा तस्य नास्ति तर्हि पशौ तन्निरूपित उद्देश्यत्वं भवति वा न भवति अवगम्यते वा इदम् इदं किमर्थम् आरभ्यते इत्युक्ते एकैकोऽपि धर्मः तत्र त्रिकद्वयं निरूपितं किल तत्र विद्यमानाः विषयाः किम् आधारीकृत्य प्रवर्तन्ते उद्देश्यत्वं वा विधेयत्वं वा उद्देश्यत्वं
मन इच्छाम् आधारीकृत्य प्रवर्तते। एवम् उपादेयत्वम् अनुष्ठानमादाय अर्थात शरीर वृत्ति क्रियामादाय तदस्ति चेदेव उपादेयत्वं निरूपयितुं शक्यते, अन्यथा न शक्यते। अवगतं वा? अवगतम्। अधुना षट्सु पदार्थेषु उभयोः पदार्थयोः निरूपणं कृतम्। अग्रे पश्यन्तु। अनुवाद्यत्व विधेयत्व धर्मौ तु शब्दोपाधिकौ, अर्थात शब्द मर्यादाम् आलोच्यैव अनुवाद्यत्वं सिद्ध्यति, विधेयत्वं वा सिद्ध्यति। कथमिति पश्यन्तु। ज्ञातस्य कथम् अनुवादः, अज्ञातस्य अनुष्ठेयत्व कथनं विधिः। ज्ञातस्य कथमिति नास्ति, मया सम्यक् न पठितं। ज्ञातस्य कथनम् अनुवादः, पूर्वं कश्चन विषयः ज्ञातः, स एव विषयः पुनः उक्तः चेत् तादृश ज्ञातस्य कथनमेव अनुवादः इत्युच्यते। तत्र कथनम् इत्युक्ते केन कथनं? शब्देन। तर्हि शब्दः ज्ञातं विषयं बोधयति चेत् तस्मिन् विषये कः भवति धर्मः? उक्तेषु षट्सु कः धर्मः भवति? उत्पाद्यत्वं, अनुवाद्यत्वं, विधेयत्वम् इति वर्तते किल। तेषु शब्देन ज्ञातः एव विषयः उक्तः चेत् तादृश ज्ञाते पदार्थे कः धर्मः भवति? अनुवाद्यत्वं भवति। तदेव अत्र उक्तं। ज्ञातस्य कथनम् अनुवादः। तदनन्तरम् अज्ञातस्य अनुष्ठेयत्व कथनं विधिः। अज्ञातः विषयः कश्चन, सः कर्तव्यत्वेन विहितः चेत् तस्मिन् पदार्थे कः धर्मः भवति? विधेयत्वं भवति। तर्हि इदं द्वयमपि शब्दधर्मः। तन्मनसि निधाय एव आदौ एव उक्तम्। अनुवाद्यत्व विधेयत्व धर्मौ तु शब्दोपाधिकौ। शब्दधर्मः इत्युक्ते शब्द उपाधिकौ धर्मौ इत्यर्थः। ज्ञातस्य कथनम् अनुवादः, अज्ञातस्य अनुष्ठेयत्व कथनं विधिः। अनन्तरम् इतोपि किं शिष्टं वर्तते? गुणत्वं प्राधान्यं, तयोः निरूपणं क्रियते। फलयागयोः साध्यसाधनत्वरूपतया प्रधानत्व उपसर्जनत्वे भवतः इत्यर्थः। एवं सति फल तत्साधनयोः स्वाराज्य याग एतावता षडपि पदार्थाः निरूपिताः, षडपि धर्माः निरूपिताः। अधुना एतेषु षट्सु के पदार्थाः कुत्र भवन्ति इति निरूपणं क्रियते। एवं सति फल तत्साधनयोः स्वाराज्य यागयोः स्वभाव पर्यालोचनायां यथा फलस्य उद्देश्यत्वादित्रिकं यागस्य उपादेयत्वादित्रिकं व्यवतिष्ठते। निरूपित प्रकारेण उद्देश्यत्वम्, अनुवाद्यत्वं, प्राधान्यम् इति एकं त्रिकं फले स्वाराज्य रूप फले भवति। तदनन्तरं यागे उपादेयत्वं, विधेयत्वं, गुणत्वम् इति इदं त्रिकं यागे भवति, व्यवतिष्ठते। यथा तिष्ठति प्रथम प्रकारे यथा तिष्ठति तथा यागेपि भविष्यति इति निरूप्यते। अभिप्रायः कः इत्युक्ते यथा तथा इति योजयित्वा उभयस्यापि निरूपणं क्रियते। पश्यन्तु, पूर्वपक्षिणा किम् उक्तं? यागस्य फलेपि अन्वयः, द्रव्येपि अन्वयः इति उक्तं। तत्र आदौ यागस्य फले अन्वयः यदा उच्यते करणत्वेन, तस्याम् अवस्थायां यथा फले उद्देश्यत्वम्, अनुवाद्यत्वं, प्राधान्यं, यागे च उपादेयत्वम्,
गुणत्वं विधेयत्वम् इति स्थितिः तथैव गुणस्य यागे अन्वयकाले यागे उद्देश्यत्वादित्रिकम् गुणे किम् उपादेयत्वादित्रिकम् इति स्थितिर्भवेत्। पंक्तेः समन्वयः कथमिति ज्ञातः वा अधुना? यथा इत्यारभ्य एकां रीतिं निरूप्य तथा इत्यारभ्य सायव रीतिः गुणस्य यागे अन्वये वक्तव्येऽपि भवति इति निरूपणं क्रियते। अवगतं वा इदम्? अवगतम्। न अहं पङ्क्तिं पठामि संशयः अस्ति चेत् पुनः कथयामि। पश्यन्तु। यथा यथा इति अधुना कुत्र उच्यते? यागस्य फले अन्वये वक्तव्ये या स्थितिः वर्तते सा स्थितिः उच्यते। यथा इत्यारभ्य यथा फलस्य उद्देश्यत्वादित्रिकं यागस्य उपादेयत्वादित्रिकं व्यवतिष्ठते तथा यागस्य वाजपेयद्रव्यस्य च साध्यसाधनभावपर्यालोचनायां यागस्य उद्देश्यत्वादित्रिकं वाजपेयद्रव्यस्य उपादेयत्वादित्रिकं च पर्यवस्यति। अधुना पंक्त्यर्थः गृहीतः वा? क्लेशः अस्ति वा? கொஞ்சம் புரியுது இந்த இடத்துல. अहं विषयः भवता तु सम्यक् अवगतः, अहं जानामि। पंक्ति शैली अन्यादिशि अस्ति, नूतनतया अस्ति इति कृत्वा क्लेशः। पश्यन्तु, अहं तमिळ् भाषायां किञ्चित् वदामि। एप्पडी यागमानது फलத்துல अन्वयिக்கிற சமயத்துல फलத்துல அனுவாத்தியத்துவம் முதலிய 3 இருக்குமோ, யாகத்துல உபாதேயத்வாதி 3 இருக்குமோ, அப்படியே இந்த குணமானது வாஜபேய திரவியமானது, பூர்வபக்ஷத்துல வாஜபேய திரவியம் சுரா திரவியம், இந்த திரவியமானது யாகத்தோடு அன்வயிக்கும் பொழுது யாகத்துல உத்தேசத்வாதித்ரிகமும் திரவியத்துல உபாதேயத்வாதித்ரிகமும் இருக்கும். இப்போ இது புரிஞ்சிருக்கா? இப்ப நான் சொன்னது புரிஞ்சிருக்கா? இதுதான் அப்படியே संस्कृतத்தில் இருக்கு. पश्यन्तु, अहम् एकवारं पुनः पंक्तिं पठामि। आदौ यागस्य फलसम्बन्धवेलायाम् इति उच्यते। फल तत्साधनयोः स्वाराज्य, पश्यन्तु, फलं किं? स्वाराज्यं, साधनं किं? यागः। तयोः अन्वयवेलायां फल तत्साधनयोः स्वाराज्य यागयोः स्वभावपर्यालोचनायां यथा फलस्य उद्देश्यत्वादित्रिकं यागस्य उपादेयत्वादित्रिकं व्यवतिष्ठते तथा यागस्य वाजपेयद्रव्यस्य च साध्यसाधनभावपर्यालोचनायां यागस्य उद्देश्यत्वादित्रिकं वाजपेयद्रव्यस्य उपादेयत्वादित्रिकं च पर्यवस्यति। यथा पंक्तिः वर्तते तथैव मया तमिळ् भाषायाम् उक्तम्। इदं किमर्थम् उच्यते? तमिळ् भाषायाम् अवगतं चेत् तत् तथैव अत्र स्वीकर्तव्यम्। पंक्त्यर्थः अधुना गृहीतः वा? ततः यागस्य फलद्रव्याभ्यां युगपत् संबंधे सति, युगपत् संबंधः युक्तः भवति इति पूर्वपक्षिणा उक्तं, परन्तु तथा युगपत् संबंधे कृते संबंधे सति विरुद्धत्रिकं त्रिकद्वयम् आपद्यते। एकत्रैव यागे विरुद्धत्रिकद्वयं सम्पत्स्यते। विरुद्धत्रिकं किमस्ति? प्रथमम् उद्देश्यत्वादित्रिकम्, अनन्तरं उपादेयत्वादित्रिकम्। इदं द्वयम् एकेन वाक्येन अवगते अर्थे
यागे इदं विरुद्धत्रिकद्वयमपि प्रसज्येत इति दोषः। इदं किमर्थं वक्तव्यम् एकेन वाक्येन इति? भिन्नेन वाक्येन लभ्यते चेत् क्लेशो नास्ति। अग्निहोत्रं जुहोति इति चिन्तयतु। अग्निहोत्रं कर्म फलोद्देशेन विधीयते, तदानीम् अग्निहोत्र होमे किं किं भवति? अग्निहोत्रस्य करणत्वेन सम्बन्धः यदा उच्यते तदानीम् अग्निहोत्रकर्मणि विरुद्धत्रिकद्वयं प्रतिपादितं किल, तत्र किं त्रिकम् एकं तत्र भवति? उपादेयत्वं, विधेयत्वं, गुणत्वं। विधेयत्वं गुणत्वं सम्यक् अस्ति। दध्ना जुहोति इति वाक्यम् आदाय चिन्तयतु, तदानीं धात्वर्थस्य करणत्वेन अन्वयः वा साध्यत्वेन अन्वयः वा? साध्यत्वेन। साध्यत्वेन। तर्हि तस्मिन्नेव अग्निहोत्रे अधुना किं त्रिकं तत्र भविष्यति? उद्देश्यत्वादि। तर्हि दोषः अस्ति किल? एकत्रैव यागे एकस्मिन्नेव कर्मणि विरुद्धत्रिकद्वयं भवता सिद्धान्तिनापि उक्तम् इति चेत् तथा नास्ति। वाक्यद्वयं वर्तते। वाक्यद्वयं तत्र यजेत् अग्निहोत्रं जुहोति इत्यत्र हु धातुना तत्कर्म लब्धम्। तेन पदेन उच्यमाने अर्थे उपादेयत्वादित्रिकं निरूपितम्। तदनन्तरं दध्ना जुहोति इत्यत्र विद्यमान हु धातुना